अक्षरमाला कंठस्थीकरणार्थम्। श्रोतुं कर्णौ वक्तुमास्यं सुहास्यं, घ्रातुं घ्राणं पादयुग्मं विहर्तुं, द्रष्टुं नेत्रे हस्तयुग्मं च दातुं, ध्यातुं चित्तं येन सृष्टं स पातु। गुणाः कुर्वन्ति दूतत्वं दूरेऽपि वसतां सतां, केतकी गन्धमाघ्राय स्वयमायान्ति षट्पदाः। भुक्त्वा तृणानि शुष्काणि पीत्वा तोयं जलाशयात्, दुग्धं यच्छन्ति लोकेभ्यो धेनवो लोकमातरः। अकृत्वा परसन्तापम् अगत्वा खलमन्दिरम्, अनुत्सृज्य सतां वर्त्म यत्स्वल्पमपि तद्बहु। यस्य षष्ठी चतुर्थी च विहस्य च विहाय च, अहं कथं द्वितीया स्यात् द्वितीयास्यामहं कथम्। प्रारभ्यते न खलु विघ्नभयेन नीचैः, प्रारभ्य विघ्नविहता विरमन्ति मध्याः। विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः, प्रारब्धमुत्तमजनान् परित्यजन्ति। स्थानभ्रष्टान् शोभन्ते दन्ता केशा नखा नराः, इति विज्ञाय मतिमान् स्वस्थानं न परित्यजेत्। दैवमेवेति स चिन्त्य न स्वोद्योगं नरस्त्यजेत्। अनुद्यमेन कस्तैलं तिलेभ्यः प्राप्तुमर्हति।